नमो नमः। दशमकक्ष्यायाः मणिका इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं पञ्चमपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति अभ्यासवशगं मनः इति। अधुना प्रथमं श्लोकं पश्यन्तु। क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशः, बुद्धिनाशात् प्रणश्यति। श्लोकस्य पदच्छेदं पश्यामः। क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशः, बुद्धिनाशात् प्रणश्यति। अस्य श्लोकस्य अन्वयं पश्यन्तु। क्रोधात् सम्मोहः भवति, सम्मोहात् स्मृतिविभ्रमः भवति, स्मृतिभ्रंशात् बुद्धिनाशः भवति, बुद्धिनाशात् प्रणश्यति। अधुना भावार्थम् अवगच्छामः। मानवः यदा क्रोधं करोति तदा तस्मात् क्रोधात् अज्ञानस्य उत्पत्तिः भवति। अज्ञानात् च तस्य स्मृतिपटले अस्थिरता अर्थात् भ्रमः उत्पद्यते। भ्रमकारणात् तस्य स्मृतेः ह्रासः अर्थात् पतनं प्रारभते। तदा तस्य बुद्धेः नाशः जायते। एवञ्च यदा बुद्धेः नाशः भवति तदा तस्य प्राणनाशः सर्वनाशश्च भवति। अधुना आङ्ग्लार्थं पश्यामः। From anger, delusion arises. Delusion leads to loss of memory. Loss of memory leads to loss of intelligence. Loss of intelligence leads to complete destruction. इदानीम् अस्य श्लोकस्य शब्दार्थान् पश्यामः। क्रोधात् इत्यत्र क्रोध इति अकारान्तपुंलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति अर्थात् कोपात्। सम्मोहः इत्यत्र सम्मोह इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् मूर्खता अथवा अज्ञानम्। सम्मोहात् इत्यत्र सम्मोह इति अकारान्तपुंलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति अर्थात् अज्ञानात्। स्मृतिविभ्रमः स्मृतेः विभ्रमः इति विग्रहः इत्यत्र स्मृतिविभ्रम इति अकारान्तपुंलिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् स्मृतौ अस्थिरता अथवा बुद्धौ भ्रमः। स्मृतिभ्रंशात् इत्यत्र स्मृतिभ्रंश इति अकारान्तपुंलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति अर्थात् स्मृतेः ह्रासात् पतनात् च। बुद्धिनाशः इत्यत्र बुद्धिनाश इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् बुद्धेः विनाशः भवति। इत्यत्र भूधातुः लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति अर्थात् जायते। बुद्धिनाशात् इत्यत्र बुद्धिनाश इति अकारान्तपुंलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति अर्थात् बुद्धेः विनाशानन्तरं। प्रणश्यति इत्यत्र प्र उपसर्गः नश् धातोः लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति अर्थात् प्राणनाशः अथवा सर्वनाशः भवति। अधुना भावम् अवगच्छामः। उत्पद्यते अर्थात् उत्पन्नः भवति। कः उत्पन्नः भवति? क्रोधः उत्पन्नः भवति। क्रोधः कस्मात् उत्पन्नः भवति? क्रोधः कामात् उत्पन्नः भवति। क्रोधात् पुनः कस्य उत्पत्तिः भवति? क्रोधात् सम्मोहस्य अर्थात् अज्ञानस्य उत्पत्तिः भवति। पुनः अज्ञानात् कः उत्पन्नः भवति? अज्ञानात् बुद्धौ भ्रमः उत्पन्नः भवति। यदा बुद्धौ भ्रमः उत्पन्नः भवति तदा किं भवति? यदा बुद्धौ भ्रमः उत्पन्नः भवति तदा स्मृतेः ह्रासः प्रारम्भः भवति।
यदा स्मृतेः ह्रासस्य प्रारम्भः भवति तदा किं भवति? यदा स्मृतेः ह्रासस्य प्रारम्भः भवति तदा बुद्धेः पूर्णरूपेण नाशः भवति। बुद्धेः नाशानन्तरं किं भवति? बुद्धेः नाशानन्तरं प्राणाः नष्टाः भवन्ति, अर्थात् सर्वनाशः भवति। अग्रिमे श्लोके श्रीकृष्णेन तस्य नाशस्य समाधानम् उक्तं। किञ्च तत्समाधानम् इति पश्यामः। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। आदौ श्लोकस्य पदच्छेदं पश्यामः। तस्मात् त्वम् इन्द्रियाणि आदौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। अस्य श्लोकस्य अन्वयं पश्यन्तु। भरतर्षभ, तस्मात् त्वम् आदौ इन्द्रियाणि नियम्य एनं ज्ञानविज्ञाननाशनं पाप्मानं हि प्रजहि। अधुना भावार्थम् अवगच्छामः। हे भरतस्य वंशे उत्पन्न अर्जुन, अयं कामः ज्ञानस्य विज्ञानस्य च नाशनं करोति। पापाचारी एवं पापशीलः अस्ति। अतः सर्वप्रथमं त्वम् एतेषु इन्द्रियेषु नियन्त्रणं कुरु, एवम् अस्य कामस्य दमनं कुरु। इदानीम् आङ्ग्लार्थं पश्यामः। Therefore, O Arjuna, the best of Bharatas, initially control the senses, overpower the lust which destroys knowledge and logic. शब्दार्थं पश्यामः। भरतर्षभ इत्यत्र भरतर्षभ इति अकारान्त पुंलिङ्गशब्दः सम्बोधनपदम् एकवचनम् अस्ति, अर्थात् हे भरतवंशे उत्पन्न। तस्मात् इत्यत्र तद् इति सर्वनामशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति। तस्मात् कारणात् अथवा अत एव इत्यर्थः। त्वम् इत्यत्र युष्मद् इति सर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अर्जुन। आदौ इत्यत्र आदि इति इकारान्त पुंलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् सर्वप्रथमम्। इन्द्रियाणि इत्यत्र इन्द्रिय इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति, अर्थात् पञ्चकर्मेन्द्रियाणि पञ्चज्ञानेन्द्रियाणि मनः च, अर्थात् एकादश इन्द्रियाणि। नियम्य इत्यत्र नि उपसर्गः यम् धातुः ल्यप् प्रत्ययः अस्ति, अर्थात् वशीकृत्य नियन्त्रितानि कृत्वा इत्यर्थः। एनम् इत्यत्र एतत् इति सर्वनामपुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कामम्। ज्ञानविज्ञाननाशनम् इत्यत्र ज्ञानविज्ञाननाशन इति अकारान्त पुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् यः ज्ञानविज्ञानयोः नाशकः तम्। पाप्मानम् इत्यत्र पाप्मन् इति नकारान्त पुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् यः पापशीलः अस्ति तं पापशीलम्। हि इति अव्ययपदं निश्चयसूचकम् अस्ति, अर्थात् निश्चयेन। प्रजहि इत्यत्र प्र उपसर्गः हन् धातुः लोट् लकार मध्यमपुरुषः एकवचनम् अस्ति, अर्थात् दमनं कुरु अथवा परित्यज। अधुना भावम् अवगच्छामः। प्रजहि अर्थात् हननं कुरु, हन्यात् हन्तव्यम्। कः हन्यात्? अर्जुनः हन्यात्। अर्जुनः कं हन्यात्? अर्जुनः एनं पापशीलं कामं हन्यात्। अर्जुनः कीदृशम् एनं पापशीलं कामं हन्यात्? अर्जुनः
ज्ञानस्य विज्ञानस्य च नाशकम् एनं पापशीलं कामं हन्यात्। अर्जुनः किं कृत्वा ज्ञानस्य विज्ञानस्य च नाशकम् एनं पापशीलं कामं हन्यात्? अर्जुनः नियम्य अर्थात् वशीकृत्य ज्ञानस्य विज्ञानस्य च नाशकम् एनं पापशीलं कामं हन्यात्। अर्जुनः किं वशीकृत्य ज्ञानस्य विज्ञानस्य च नाशकम् एनं पापशीलं कामं हन्यात्? अर्जुनः इन्द्रियाणि वशीकृत्य ज्ञानस्य विज्ञानस्य च नाशकम् एनं पापशीलं कामं हन्यात्। अर्जुन इति पदस्य कृते अत्र किं पदं प्रयुक्तम् अस्ति? अर्जुन इति पदस्य कृते अत्र भरतर्षभ इति पदं प्रयुक्तम् अस्ति। एतत् सर्वं श्रुत्वा अर्जुनः पुनः वदति। अर्जुनः उवाच चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। आदौ श्लोकस्य पदच्छेदं पश्यामः। चञ्चलं हि मनः कृष्ण प्रमाथि बलवद् दृढं तस्य अहं निग्रहं मन्ये वायोः इव सुदुष्करम्। अन्वयं पश्यन्तु। कृष्ण मनः हि चञ्चलं प्रमाथि बलवद् दृढम् अहं तस्य निग्रहं वायोः इव दुष्करं मन्ये। भावार्थं पश्यामः। हे श्रीकृष्ण एतत् मनः चञ्चलम् अर्थात् अस्थिरम् अस्ति, सर्वदा दुःखम् एव ददाति। शक्तियुक्तम् अर्थात् सशक्तम् अस्ति, सर्वदा उद्वेगं जनयति। अतः अहं मनसः नियन्त्रणं पवनसदृशं कठिनम् इति चिन्तयामि। इदानीं श्लोकस्य आङ्ग्लार्थं पश्यामः। Arjuna said, O Krishna, the mind is indeed unstable, turbulent, obstinate and strong. And to subdue it, it seems to me, is more difficult than controlling the wind. अधुना शब्दार्थान् पश्यामः। मनः इत्यत्र मनस् इति सकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् चित्तम्। हि इति अव्ययपदम् अस्ति, निश्चयेन इति अर्थं बोधयति। चञ्चलम् इत्यत्र चञ्चल इति अकारान्त नपुंसकलिङ्गविशेषणशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अस्थिरम् अथवा चलायमानम्। प्रमाथि इत्यत्र प्रमाथिन् इति नकारान्त नपुंसकलिङ्गविशेषणशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् दुःखदायकम्। बलवद् इत्यत्र बलवद् इति दकारान्त नपुंसकलिङ्गविशेषणशब्दस्य प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् शक्तियुक्तम्। दृढम् इत्यत्र दृढ अकारान्त नपुंसकलिङ्गविशेषणशब्दस्य प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् सशक्तम्। अहम् इत्यत्र अस्मद् इति दकारान्त सर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अर्जुनः। तस्य इत्यत्र तद् इति दकारान्त सर्वनामशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् मनसः अथवा चित्तस्य। निग्रहम् इत्यत्र निग्रह इति अकारान्त पुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् नियन्त्रणम्। वायोः इत्यत्र वायु इति उकारान्त पुंलिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् पवनस्य। इव इति अव्ययपदम् अस्ति, अर्थात् समानम् अथवा सदृशम्। सुदुष्करम् इत्यत्र सुदुष्कर इति अकारान्त पुंलिङ्गविशेषणशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् अत्यन्तम् एव कठिनम्। मन्ये इत्यत्र मन् धातुः आत्मनेपदं लट् लकारः
उत्तमपुरुषः एकवचनम् अस्ति, अर्थात् अवगच्छामि अथवा विचारयामि। अधुना भावम् अवगच्छामः। अहम् अर्थात् अर्जुनः। अर्जुनः किं मन्यते? अर्जुनः अत्यन्तं कठिनं मन्यते। अर्जुनः किम् अत्यन्तं कठिनं मन्यते? अर्जुनः मनसः नियन्त्रणम् अत्यन्तं कठिनं मन्यते। अर्जुनः मनसः नियन्त्रणं कस्य इव अत्यन्तं कठिनं मन्यते? अर्जुनः मनसः नियन्त्रणं वायोः इव अत्यन्तं कठिनं मन्यते। कथम् अर्जुनः मनसः नियन्त्रणं वायोः इव अत्यन्तं कठिनं मन्यते? यतोहि यथा वायुः चञ्चलः भवति तथैव मनः अपि चञ्चलं भवति। अतः अर्जुनः मनसः नियन्त्रणं वायोः इव अत्यन्तं कठिनं मन्यते। किम् एतत् मनः केवलं चञ्चलम् एव अस्ति? न, एतत् मनः केवलं चञ्चलम् एव न, अपितु मनः प्रमाथि अर्थात् दुःखदायकम् अस्ति। मनः बलवत् अर्थात् शक्तियुक्तम् अस्ति। मनः दृढम् अर्थात् सशक्तम् अस्ति। अर्जुनस्य समस्यां श्रुत्वा श्रीकृष्णः वदति। श्रीकृष्णः उवाच, असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। इदानीं श्लोकस्य पदच्छेदं पश्यामः। असंशयं महाबाहो मनः दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। श्लोकस्य अन्वयं पश्यन्तु। महाबाहो कौन्तेय असंशयं मनो दुर्निग्रहं चलम् अस्ति। एतत्तु अभ्यासेन वैराग्येण च गृह्यते। अधुना भावार्थं पश्यामः। हे महाभुज अर्जुन, अत्र सन्देहः न वर्तते यत् मनः अस्थिरं चञ्चलं च अस्ति। अस्य निग्रहणम् अतीव कठिनम् अस्ति। परन्तु हे कुन्तीपुत्र, अभ्यासेन अर्थात् नित्यप्रयासेन एवं वैराग्येण अर्थात् विरक्तभावेन च शनैः शनैः मनसः नियन्त्रणं शक्यम् अस्ति। इदानीं श्लोकस्य आङ्ग्लार्थं पश्यामः। Shri Krishna said, "No doubt, O mighty son of Kunti, it is very difficult to control the restless mind, but by constant practice and detachment, it becomes pliant and amenable." शब्दार्थान् पश्यामः। श्रीकृष्णः इत्यत्र श्रीकृष्ण इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कृष्णः। उवाच इत्यत्र वच् धातुः लिट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उक्तवान्। महाबाहो इति सम्बोधनपदम् अस्ति। विशालभुज इति अस्य अर्थः अस्ति, अर्थात् हे विशालभुज। महान्तौ बाहू यस्य सः महाबाहुः। सम्बोधने महाबाहो। कौन्तेय इति सम्बोधनपदं वर्तते। कुन्तीपुत्र इत्यर्थः। असंशयम् इत्यत्र न संशयः इति विग्रहः, अर्थात् निस्सन्देहम् अथवा सन्देहरहितम्। दुर्निग्रहम् इत्यत्र दुर्निर् उपसर्गपूर्वकं ग्रह धातुः अप् प्रत्ययः अकारान्त नपुंसकलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। वशीकरणं कठिनम् इत्यर्थः। चलम् इत्यत्र चल इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अस्थिरम्। अभ्यासेन इत्यत्र अभ्यास इति अकारान्त पुंलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। नित्यप्रयासेन
वैराग्येण इत्यत्र वैराग्य इति अकारान्त नपुंसकलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। विरक्तभावेन इत्यर्थः। गृह्यते इत्यत्र ग्रहधातुः आत्मनेपदं लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् वशीकर्तुं शक्यते इति। अधुना भावम् अवगच्छामः। गृह्यते अर्थात् वशीक्रियते। किं वशीक्रियते? मनः वशीक्रियते। मनः केन वशीक्रियते? मनः अभ्यासेन वशीक्रियते। मनः पुनः केन वशीक्रियते? मनः अभ्यासेन वैराग्येण च वशीक्रियते। कीदृशं मनः अभ्यासेन वैराग्येण च वशीक्रियते? चञ्चलं मनः अभ्यासेन वैराग्येण च वशीक्रियते। पुनः कीदृशं मनः अभ्यासेन वैराग्येण च वशीक्रियते? दुर्निग्रहं मनः अभ्यासेन वैराग्येण च वशीक्रियते। दुर्निग्रहं चलं मनः अभ्यासेन वैराग्येण च वशीक्रियते इति कः उक्तवान्? दुर्निग्रहं चलं मनः अभ्यासेन वैराग्येण च वशीक्रियते इति श्रीकृष्णः उक्तवान्। श्रीकृष्णः कथम् उवाच असंशयं दुर्निग्रहं चलं मनः अभ्यासेन वैराग्येण च वशीक्रियते? श्रीकृष्णः उवाच महाबाहो कौन्तेय असंशयं दुर्निग्रहं चलं मनः अभ्यासेन वैराग्येण च वशीक्रियते। मित्राणि, एतावता अस्माभिः पञ्चमः पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।